ओम श्री परमात्मने नमः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे विंशोऽध्यायः श्रीगणेशाय नमः। श्रीशुक उवाच। अतः परं प्रक्षारीणां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते। जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारस्तावता क्षारोदधिना परिवेष्टितो यथा मेरुर्जम्वाख्येन लवणोदधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिखा बाह्योपवनेन प्रक्षो जम्बूप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरुपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मजो इध्मजिह्वः स्वं दीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्य आकलय्य स्वयमात्मयोगेनोपरराम शिवं यवसं सुभद्रं शान्तं क्षेममममृतमभयमिति वर्षाणि तेषु गिरयो नद्यश्च सप्तैवाभिज्ञाताः। मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्ठीवो मेघमाल इति सेतुशैलाः। अरुणानृम्णाङ्गिरसी सावित्री सुप्रभाता ऋतम्भरा सत्यम्भरा इति महानद्यः। यासां जलोपस्पर्शन विधूतरजस्तमसो हंसपतङ्गोर्ध्वायन सत्याङ्गसंज्ञाश्चत्वारो वर्णाः सहस्रायुषो विबुधोपमसन्दर्शनप्रजननाः। स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यमात्मानं यजन्ते। प्रत्नस्य विष्णोरूपं यत्सत्यस्यर्तस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मा मीममहीति। प्रक्ष्वादिषु पञ्चसु पुरुषाणां मायुरिन्द्रियमोज सहोबलं बुद्धिर्विक्रम इति च सर्वेषां मौत्पत्तिकी सिद्धिरविशेषेण वर्तते। प्लक्ष स्वसमानेनेक्षुरसोदेनावृतो यथा तथा द्वीपोऽपि शाल्मलो द्विगुणविशालः समानेन सुरोनेनावृत परिवृङ्क्ते। यत्र ह वै शाल्मली प्लक्षायामा यस्यां वाव किल निलयमाहुर्भगवतश्छन्दस्तुतः पतत्रिराजस्य सा द्वीपहूतये उपलक्ष्यते। तद्द्वीपाधिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्य सप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यभजत् सुरोचनं सौमनस्यं रमणकं देववर्षं पारिभद्रमाप्यायनमविज्ञातमिति। तेषु वर्षाद्रयो नद्यश्च सप्तैवाभिज्ञाताः स्वरसः शतशृङ्गो वामदेव कुन्दो मुकुन्द पुष्पवर्ष सहस्रश्रुतिरिति। अनुमतिस्सीनी वाली सरस्वती कुहूरजनी नन्दाराकेति। तद्वर्षपुरुषाः श्रुतधर वीर्यधर वसुन्धरे शन्धरसंज्ञाम् भगवन्तम् वेदमयम् सोममात्मानम् वेदेन यजन्ते। स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्ध सोमो न
आस्तितिम् एवं सुरोदाद्वहिस्तद्विगुण समानेनावृतो घृतोदेन यथा पूर्व कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतस्तद्वीपाख्याकरो ज्वलन इवापरः श्वशष्परोचिषादिशो विराजयति तद्वीपपतिः प्रियव्रतो राजन् हिरण्यरेतो नाम स्वम् द्वीपम् सप्तभ्य स्वपुत्रेभ्यो यथा भागम् विभज्य स्वयम् तप आतिष्ठत वसुवसुदान दृढरुचिनाभिगुप्तस्तुत्य व्रतविविक्तवामदेव नामभ्यः तेषाम् वर्षेषु सीमाविरयो नद्यश्चाभिज्ञाताः सप्त सप्तैव चक्रश्चतुश्रृङ्गः कपिलश्चित्रकूटो देवानिक ऊर्ध्वरोमा द्रविण इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा घृतच्युता मन्त्रमालेति यासाम् पयोभिः कुशद्वीपौकस कुशलकोविदाभियुक्तकुलकसंज्ञा भगवन्तम् जातवेदसरूपिणम् कर्मकौशलेन यजन्ते परस्य ब्रह्मणः साक्षाज्जातवेदोऽसि हव्यवात् देवानाम् पुरुषाङ्गानाम् यज्ञेन पुरुषम् यजेति तथा घृतोदाद्बहिः क्रौञ्चद्वीपो द्विगुणस्वमानेन क्षीरोदेन परित उपक्लुप्तो घृतो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो द्वीपनाम निर्वर्तक आस्ते योऽसौ गृहप्रहरणोन्मथितनितम्बकुञ्जोऽपि शिरोदेनाशिच्यमानो भगवता वरुणेनाभिगुप्तो विभवो बभूव तस्मिन्नपि प्रियव्रतो घृतपृष्ठो नामाधिपतिः स्वद्वीपे वर्षाणि सप्त विभज्यतेषु पुत्रनामसु सप्तरिक्थादान् वर्षपान्निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशस आत्मभूतस्य हरेश्चरणारविन्दमुपजगाम आमो मधुरुहो मेघपृष्ठ सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति घृतपृष्ठः सुतास्तेषाम् वर्षगिरय सप्त सप्तैव नद्यश्चाभिख्याताः शुक्लो वर्धमानो भोजन उपवर्हिणो नन्दो नन्दनः सर्वतो भद्र इति अभया अमृतौघा आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति यासामम्भ पवित्रममलमुपयुञ्जानाः पुरुषऋषभद्रविणदेवकसंज्ञा वर्षपुरुषा आपोमयम् देवमपाम् पूर्णेनाञ्जलिना यजन्ते आपस्पुरुषवीर्यास्थ पुनन्तीर्भूर्भुवस्वः तानः पुनीतामीवग्नीः स्पृशतामात्मना भुव इति एवम् पुरस्तात् क्षीरोदात् परित उपवेशित शाकद्वीपो द्वात्रिंशलक्षयोजनायामः समानेन च दधिमण्डोदेन परितो यस्मिन् शाको नाम महिरुह स्वक्षेत्रव्यपदेशको यस्यः महासुरभिगन्धस्तम् द्वीपमनुवासयति तस्यापि प्रियव्रत एवाधिपतिर्नाम्ना मेधातिथिः सोऽपि विभज्य सप्तवर्षाणि पुत्रनामानि तेषु स्वात्मजान्
पुरोजव मनोजव पवमान धूम्रानी कचित्र रेफ बहुरूप विश्वधार संज्ञानिधाप्याधिपतिन् स्वयं भगवत्यनंत आवेशित मतिस्तपोवनं प्रवीवेश। एतेषां वर्ष मर्यादा गिरयो नद्यश्च सप्त सप्तैव ईशान उरुशृंगो बलभद्रशतकेसर सहस्रस्त्रोतो देवपालो महानस इति। अनधार्युर्दा उभयस्पृष्टिरपराजिता पञ्चपदी सहस्रस्तुतिर्निजधृतिरिति। तद्वर्षपुरुषा ऋतव्रत सत्यव्रत दानव्रतानुव्रतनामानो भगवन्तं वायव्यात्मकम् प्राणायामविधूतरजस्तमसः परमसमाधिना यजन्ते। अन्तः प्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वशे स्फुटम्। एवमेव दधिमण्डोदात् परतः पुष्करद्वीपस्ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वादूदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत्पुष्करम् ज्वलनखशिखामलकनकपत्रायुतायुतम् भगवतः कमलासनस्याध्यासनम् परिकल्पितम्। तद्वीपमध्ये मानसोत्तरया नामैक एवार्वाचीन पराचीन वर्षयोर्मर्यादाचलो युतयोजनोच्छायायामो यत्र तु चतसृषु दिक्षु चत्वारि पुराणि लोकपालामिन्द्रादीनां यदुपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकम् चक्रम् देवानामहोरात्राभ्याम् परिभ्रमति। तद्वीपस्याप्यधिपतिः प्रयव्रतो वीतिर्होत्रो नामैतस्यात्मजौ रमणकधातकिनामानौ वर्षपति निजुज्य स स्वयम् पूर्वजवत् भगवत्पकर्मशील एवास्ते। तद्वर्षपुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मकेण कर्मणाराधयन्तीदं चोदाहरन्ति। यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोऽर्चयेत् एकान्तमद्वयं शान्तं तस्मै भगवते नम इति। ऋषिरुवाच ततः परस्तालोकालोकनामाचलो लोकालोकयोरन्तराले परित उपक्षिप्तः यावन्मानसोत्तरमेर्वोरन्तरम् तावती भूमिः काञ्चन्यन्यादर्शत लोपमायस्याम् प्रहितः पदार्थो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृतासीत्। लोकालोक इति समाख्या यदनेनाचलेन लोकालोकस्यान्तर्वर्तिनावस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनाम् ध्रुवापवर्गाणाम् ज्योतिर्गणानाम् गभस्तयोर्वाचीनौ स्त्रीलोकानावितन्वानाम् कदाचित्पराचीना भवितुमुत्सहन्ते तावन्दुन्नहनायामः। एतावान् लोकविन्यासो मानलक्षणसंस्थाभिर्विचिन्तित कविभिः स तु पञ्चाशत्कोटिगणितस्य भूगोलस्य तुरीयभागोऽयम्
लोकालोकाचनः तदुपरिष्टात् चतुःसृष्वाश्वास्वात्म योनिनाखिल जगद्गुरुणा विधि निवेशिता ये द्विरदपतय वृषभ पुष्करचूड वामनो पराजित इति सकललोकस्थितिहेतवः तेषाम् स्वविभूतीनाम् लोकपालानाम् च विविधवीर्योपबृंहणाय भगवान् परममहापुरुष महाविभूतिपतिरन्तर्याम्यात्मनो विशुद्धसत्त्वम् धर्मज्ञान वैराग्यैश्वर्याद्यष्ट महासिद्ध्युपलक्षणम् विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजवरायुधोपशोभितैर्निजभुजदण्डैः सन्धारयमाण तस्मिन् गिरिवरे समन्तात् सकललोक स्वस्तय आस्ते आकल्पमेवं वेषं गत एष भगवानात्मयोगमायया विरचित विविधलोकयात्रा गोपीथायेत्यर्थः योऽन्तर्विस्तार एतेन ह्यलोकपरिमाणम् च व्याख्यातम् तद्बहिर्लोकालोकाचलात् ततः परस्ताद्योगेश्वरगतिम् विशुद्धामुदाहरन्ती अण्डमध्यगतः सूर्यो द्यावा भूम्योर्यदन्तरम् सूर्याण्डगोलयोर्मध्ये कोट्यस्युः पञ्चविंशतिः मृतेण्ड एष एतस्मिन् यद्भूत्ततो मार्तण्ड इति व्यपदेशः हिरण्यगर्भ इति यद्भिरण्याण्डसमुद्भवः सूर्येण हि विभज्यन्ते दिशः खं द्यौर्महिभिदा स्वर्गापवरगौ नरका रसौ कांसि च सर्वशः देवतिर्यं मनुष्याणाम् सरीसृपसवीरुदाम् सर्वजीवनिकायानाम् सूर्य आत्मा दुगीश्वरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे विंशोऽध्यायः श्रीकृष्णार्पणमस्तु हरये नमः हरये